హరి ఓం శ్రీమన్నారాయణీయము యాభై ఏడవ దశకము ప్రలంబాసుర రాఖ క్వాద రామ సఖ क्वापि दिने कामदा भगवन् गतो भवान् विपिनम् भगवन् गतो भवान् विपिनम् सूनुभिरपि गोपानां सूनुभिरपि गोपानां धेनुभिरभि संवृतो लसद्वेषः धेनुभिरभि संवृतो लसद्वे रामसखः क्वापि दिने कामदा भगवन् गतो भवान् विपिनम् सूनुभिरपि गोपानाम् धेनुभिरभि संवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरं सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां बृन्दावनश्रियं विमलां काण्डीरैः सहबालैः काण्डीरैः सहबालैः भाण्डीरकमागतो वटं क्रीडन् भाण्डीरकमागतो वटं क्रीडन् सन्दर्शयन् बलाय स्वैरं बृन्दावनश्रियं विमलां काण्डीरै सह भाण्डीरकमागतो वटं क्रीडन् तावत् तावकनिधनस्पृहयालुः तावत् वक निधनस्पृहयालुः दैत्यः प्रलम्बनामा दैत्यः प्रलम्बनामा प्रलम्बाहुं भवन्तमापेदे प्रलं भवन्तमापेदे तावतावकनिधनस्पृहयालुर्गोपमूर्तिर दयालुः दैत्यः प्रलम्बनामा प्रलम्बभागुं भवन्तमापेदे जानन् जानन्नप्यभिजानन्नि वधेन समं निबद्ध सौहार्दः समं निबद्ध सौहार्दः वट पटु पशुपव्याबद्धम् वटनिकटे पटु पशुप्याबद्धम् द्वन्द्वयुद्धमार द्वन्द्वयोमारब्धः चवर्णदीर्घो मारब्धा आरब्धाः जानन् लभ्य विजानन्निवतेन समं निबर्ध वटनिकटे पटु पशुप्याबर्दम् द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् गोपान् विभज्य तन्वन् गोपान बलभद्रकम् भवत् कमपि सङ्घं बलभद्रकं भवत्कमपि त्वद्बलभीरुं दैत्यं त्वद्बल दैत्यं दैत्यम् त्वद्बलगतमन्वमन्यथा भगवन् त्वद्बल भगवन् गोपान् विभज्य तन्वन् सङ्गम् बलभद्रकम् भवत्कमपि त्वद्बलभीरुम् दैत्यम् द्बलगतमन्वमन्यथा भगवन् कल्पितविजेतृवहने समरे कल्पित समरे परयूथगम् स्वदयिततरं तरम् स्वदयिततरं स्वदयित श्रीमा శ్రీదామన్మదత్త శ్రీదామాన మధత్త శ్రీదామన్మదత్త శ్రీధామ శ్రీదామ శ్రీదాముడు అంటే కుచేలుడు కుచే శ్రీదామాన మధత్తా శ్రీదామాన మదత్త పరాజితో భక్తి तदासतां प्रथयन् पराजितो भक्तदासतां प्रथयन् कल्पित विजेतृवहने समरे परयूधगं स्वदयिततरम् श्रीदामानमदत्ताः पराजितो भक्तदा सताम् प्रदयन् एवं बहुषु विभूमन् एवं बहुषु विभूमन् बालेषु वहत्सु वाह्यमानेषु बालेषु वहत्सु वाह्यमानेषु राम प्रलम्बो राम विजितः प्रब प्रलम्बो जहारतम् दूरतो भवद्भीत्या जहारतम् दूरतो भवद्भीत्या एवं बहुषु विभूमन् बालेषु वहत्सु वाह्यमानेषु रामविजितः प्रलम्भो जहारतं दूरतो भवद्भीत्या त्वद्दूरं गमयन्तं तं त्वद्दूरं गमयन्तं तं दृष्ट्वा तं तं। हलिनि विहित गरिमभरे दृष्ट्वा हलिनि विहित घरिमभरे दैत्यः स्वरूपमागाद्यद्रूपात् दैत्यः स्वरूपमागाद्यद्रूपात् सहि बलोऽपि चकितोभूत् सहि बलोऽपि चकितोभूत् त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमभरे दैत्यः स्वरूपमादाद्यद्रूपात् स हि बलोऽपि उच्यतया दैत्यतनोः उच्यतया दैत्यतनोः त्वन्मुखमालोक्य दूरतो रामः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या विगतभयो दृढमुष्ट्या भृषदुष्टं सपद् पिष्टवानेन बृसदृष्टम् सपदि पिष्टवानेन उर्चतया दैत्यतनोस्त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या भ्रुसदृष्टं सपदि पिष्टवानेन हत्वा दानववीरं प्राप्तम् हत्वा दानववीरं प्राप्तम् दानव बलमालिलिङ्गिथ प्रेम्णा बलमालिलिङ्गित प्रेम्णा तावन्मिलतोर्युवयोः शिरसि पावन् मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः कृता पुष्पवृष्टिरमरगणैः हत्वा दानववीरं प्राप्तं बलमालिलिङ्गेम्णा पावन् मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानाम् आलम्भो भुवनानां प्रालम्बं निधनमेव मारचयन् प्रालम्भं निधनमेव मारचयन् कालं विहाय सद्यो कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशान् लोलम्बरुचे हरे हरे क्लेशान् आलम्बो भुवनानां प्रालम्बं निधनमेव मारचयन् కాలం విహాయ లోలం రుచే హరే హరే క్లేశ ప్రలంబాసుర వధాను ఎవరి ఏడో దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿಹಿ ಹರಿಹಿವು